सर्वेभ्यः स्वतंत्रता दिवस हार्दिक शुभकामना। अथ वयं सर्वे अस्माकं भारतदेशस्य अष्टसप्ततिः स्वतंत्रता दिवसे दिनोत्सव आचर्यन्ते। स्वतंत्रता दिवस भारतस्य प्रमुख राष्ट्रपर्व अस्ति। 1947 तस्मै वर्षस्य अगस्त मासस्य पञ्चदश दिनाङ्के भारतगणराज्यं स्वतन्त्रम् अभवत्। अतः अयं दिवसः स्वतंत्रता दिवस इति कथ्यते। स्वतंत्रता सर्वेभ्यः प्राणिभ्यः प्रिया, अत एव सर्वे भारतीयाः इयम् उत्सवं प्रतिवर्षं समायोजयन्ति। स्वतंत्रता दिवस भारतीयजनानां सहस्रविजयस्य च प्रतीकमस्ति। अस्मिन् दिवसे राष्ट्रपतिः राष्ट्रं सम्बोधितवान्। देशप्रधानमन्त्री रक्तदुर्गे ध्वजम् आरोहित। अयं दिवसे इतिहासे सुवर्णाक्षरे अंकितः अस्ति। अस्माकं राष्ट्रीयतायाः प्रतीकमस्ति। स्वतंत्रता दिवसे अस्मिन् भवान् भारतीयान् भेदभावान् विस्मृत्य एकभावेन राष्ट्रसेवार्थं च प्रेरयन्ति। जय हिंद, जय भारत, जय श्रीलंका। धन्यवाद।